कैलिस्तुष्टवागुंसस्तनोभिः यसेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खलिलं ब्रह्मासि त्वं साक्षादात्मासि नित्यं संवच्मि सत्यं स्वामिवारिकी आह्वान अभिषेकं చేసుకున్నామా అవతారం అవశ్రోతారం అవదాతారం అవధాతారం అవానుజానమవశిష్యం అవపశ్చాతాదో అవపరస్తాదో అవతరతాదో అవదక్షిణాతాదో అవచోద్భాతాదో అవధరతాదో సర్వదో మాం పాహి పాహి సమంతాదం त्वं वाजिमयस्त्वं जन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दविधियो त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो सर्वं जगदं तत्त्वजाये सर्वं जगदिदं तत्त्वाय सुखदे सर्वं जगदं मया सर्वं जगदं मयि मूर्त्यसि वयद्वयं भूमिरावोरमानिदयः त्वं तत्त्वादि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं मार्गत्रयातीतः। त्वं मूलाधारस्थिरोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोऽध्यायनित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरो गणपतिबीजऋषिः छन्दो देवताः विनादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वरः परतः अध्येन्द्रसितं तारेण रुद्धं एतत्तव मनस्वरूपं